ॐ ॐ ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। समस्तजनकल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं सद्गुरुं ब्रह्मविद्वरम्। यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। प्राणान् नमो भगवते पुरुषाय तुभ्यम्। ॐ नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ईश्वरः परमः कृष्णः सच्चिदानन्दविग्रहः अनादिरादिर्गोविन्दः सर्वकारणकारणम्। कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियम्। कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे पृथासुतम्। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। रमापतिपदां भोज परिस्फुरति मानसं सेनापतिमहं वन्दे विश्वक्सेनं निरन्तरम्। प्रह्लाद नारद पराशर पुण्डरीक व्यासम्बरीश शुक शौनक भीष्मदाल्भ्यान् रुक्माङ्गदार्जुन वसिष्ठ विभीषणादीन् पुण्यानिमान् परमभागवतान् स्मरामि। ॐ नमो भगवते वासुदेवाय। जन्माद्यस्य यतोऽन्वयादितरतः चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदाय यथा विनिमयः यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकम् सत्यं परं धीमहि। धर्मः प्रोज्झितकैतवोऽत्र परमः निर्मत्सराणां सताम् वैद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते प्रकृतिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयम् मुहुरहो रसिका भुवि भावुकाः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरह कातर आजुहाव। पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतितितीर्षतान्तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यम् तं व्याससूनुमुपयामि गुरुं मुनीनाम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय
नमस्ते पङ्कजाङ्घ्रये यस्य भगवताख्या सर्वेषां भक्तिदां नृणां सेव करुणा सिन्धुः बोधितात्मा गुरुर्मम तस्मै श्रीवासुदेवाय धरणीसुररूपिणे गुरुवायुपुरेशाय तुभ्यं श्रीगुरवे नमः शङ्खचक्रगदा पद्मधारिणे गुरुरूपिणे गुरुवायुपुरेशाय वासुदेवाय ते नमः संसारसागरे मग्नं दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवात् श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव शुकरूपप्रबोधत्य सर्वशास्त्रविशारद एतत्कथा प्रकाशेन मदज्ञानं विनाशय पीताम्बरं करविराजितचक्रशङ्खं कौमोदकी सरसिजं करुणासमुद्रम् राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि वातालयेशमनिशं हृदि भावयामि. Pranams to the Lord. Pranams to all the Mahatmas in tonight's Srimad Bhagavad Mahapuran session. We have finished first 18 chapters. On the last chapter, we are to complete the canto. It's such a lovely moment. And may His grace continue to be on us. We have taken the longest time to do this because we didn't have for so long in between last year and then the year before that when I was relocating and all. So many things happened. But yet, it's His Krupanas that He has held us together in spite of all the odds. And here we stand tonight to complete the first canto. So, without wasting any time, let us begin directly. All mantras are big till about the first, means most of the chapter, till the 31st verse. It's all big verses. Only the last 9 verses are small verses. So, we might require little more time. We take it on from there. Raise your hands. I see Rajeshwaruji's is a marker. Over. अथैकोनविंशोऽध्यायः अथ एकोविंशतिथ्यो प्लीज रिपीट अगेन एकोविंशति अथ एकोनविंशोऽध्यायः अथ एकोनविंशोऽध्यायः correct yes. So in this chapter 19th chapter Parikshit is going to take a vow of fasting till death and Shuka is going to pay a visit to him. That's about the chapter. Suta uvacha सूत उवाच महीपतिस्त्वथ तत्कर्मगर्ह्यम् महीपतिस्त्वथ तत्कर्मगर्ह्यम् correct विचिन्तयन्नात्मकृतं सुदुर्मनाः विचिन्तयन्नात्मकृतं सुदुर्मनाः अहो मया नीचमनार्यवत्कृतम् अहो मया नीचमनार्यवत्कृतम् निरागसि ब्रह्मणि गूढतेजसि निरागसि ब्रह्मणि गूढतेजसि ध्रुवन्ततो मे. Do you want to do one by one or you don't mind doing 10 together? No, I don't mind any. You don't mind, right? Yeah. So that I see 4 hands raised, 40 shlokas. We'll do each 10 verses. Okay. ध्रुवन्ततो मे कृतदेव हेलनात्
ध्रुवन्ततो मे कृतदेव हेलनात्. Duratyayam vyasanannati. Sorry, I didn't count Shri Hariji into it. So we have 11. Oh, I saw your message also popping out now. So we are 11, and so we will do, 8 verses. yeah, about that, because the last is a small verses. So we can do actually, so 5. Okay. Yeah, 8 verses 5. Yeah, 8 verses we can do. Yeah. And I'll 5. Okay. ध्रुवन्ततो मे कृतदेव हेलनात् ध्रुवन्ततो मे कृतदेव हेलनात्. दुरत्ययं व्यसनन्नातिदीर्घात् दुरत्ययं व्यसनन्नातिदीर्घात्. ततस्तु कामं त्वघनिष्कृताय. In my book, it is Hyaga is there. Okay, so he or Tadastu ka. tu are pada purnarthak. So if you read as your book also, no problem. See, it is Okay. tadastu kamam tu agha or he agha. So if we break the sandhi tvaghas, tu agha or he agha will be Okay. same. So tu Okay. or he are pada purnarthak. So you can read whatever it's in. Yeah? The meaning is not changing. Okay. Tadastu kamam tvaghanishkritaya. तदन्तु कामस्थिहग निष्कृताय. Tadan is not there. No is not there. Only sir. Tadastu kamam tvaghanishkritaya. 1 minute. तदस्तु कामन्त्वघ निष्कृताय. Correct. यथा न कुर्यां पुनरेव मद्धा यथा न कुर्यां पुनरेव मत्था. अद्यैव राज्यं बलवृद्धकोशम् अद्वैव राज्यं अद्यैव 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 राज्यं बलमृद्धकोशम् प्रकोपितः ब्रह्मकुलानलो मे. प्रकोपितब्रह्मकुलानलो मे. रहत्वभद्रस्य पुनर्न मे भूत्. दहत्व भद्रस्य पुनर्न मे भूत्. पापीयसी धीर्द्विजदेव गोभ्यः. पापीयसीति द्विजदेव गोभ्यः. One minute. Amrita ji, do you read Devanagari script? Yes, ma'am. Yes. Okay, so if you can type your number in the chat box, can Huh. anyone sitting in Singapore just take picture of this chapter and send her so that she Okay. can follow this. So Yeah. somebody will send you right now so Okay. that you are there in it. Suddenly it's strike. God is from where the thoughts come, and I'm thinking of you that you're not having the text. How do I? So there was like so much obstruction in going ahead. So this idea has come. Somebody will help you. Just type your number over there. Okay. Somebody from Singapore group will send We it to will you send right Sure. now. Okay. Okay, Okay. thank Thank you. you. Thank you, sir. Shall I read the 3? No, we'll go for the 8, no? Or you want to do Okay. 3, 3? No, Otherwise, you no. do 4, 4. You can do 8 Okay. together, then we can go 8 together. 8 I can do, no problem. No But problem. Okay. everybody should get the turn, no? That's why. So 8 All will the everybody will get. okay, no Okay. problem. सचिन्तयन्नित्थमथा शृणोद्यथा सचिन्तयन्नित्थमथा शृणोत्यथा. मुनेः सुतोक्तो निर्वृतिस्तक्षकाख्यः मुने सुतोक्तो निर्वृतिस्तक्षकाख्यः. साधु मेनेन चिरेण तक्षकात् ससाधु मे तक्षकान् ओके ससाधुमेनेन चिरेण तक्षकात्. अलं प्रसक्तस्य विरक्तिकारणम्. अलं प्रसक्तस्य विरक्तिकारणम्. Okay, we'll do like this. We'll do 2 rounds. 4, 4, 4 we will divide.
so that one who is in the end does not get only smaller verses and is a part of the bigger verses also. Okay. So you do 4 verses. I'll complete one round and then again I'll come to you for the next 4 verses. We'll do Okay. that. No problem. सूत उवाच महीपतिस्त्वध तत्कर्मगर्ह्यम् विचिन्तयन्नात्मकृतं सुदर्शनाः सुदुर्मनाः I'm sorry. No problem. अहो मया नीचमनार्यवत्कृतं निरागसि ब्रह्मणि गूढतेजसी ध्रुवन्ततो मे कृतदेवहेलनात् दुरत्ययं व्यसनं नातिदीर्घात् तदस्तु कामन्त्व अघट् निष्कृताय मे. Correct? Yes. यथा न कुर्यां पुनरेवं राज्यं बलमृतं प्रकोपित ब्रह्मकुलो नलो मे अद्रन्न मे भूत् पापीयसीद्धि देवगोभ्यः सचिन्तयन्नित्थमथा शृणोत्यथा मुने सुतोक्तो निर्वृतिस्तक्षकाख्यः ससाधु मेनेन चिरेण तक्षकात् अलं प्रसक्तस्य विरक्तिकारणम्. Thank you, Rajamma. Correct? Yes, Okay. perfect. Thank you. We'll continue for our next 4 verses with Lataji. अथो विहाये मम मुञ्चलोकम् अथो विहाये मम मुञ्चलोकम् विमर्शितौ हेयतया पुरस्तात् विमर्शितौ हेयतया पुरस्तात् कृष्णाभिसेवामधिमन्यमानः कृष्णाङ्घ्रिसेवामधिमन्यमान मनः विसर्ग कृष्णाङ्घ्रिसेवामधिमन्यमानः उपाविशत्प्रायममर्त्यनद्याम् या वै लसच्छ्रीतुलसी विमिश्र कृष्णाङ्घ्रि. So we cannot pause in that whole samasa. या वै लसच्छ्रीतुलसी विमिश्र कृष्णाङ्घ्रिरेण्वभ्यधिकाम्बुनेत्री या वै लसच्छ्रीतुलसी विमिश्र कृष्णाङ्घ्रिरेण्वभ्यधिकाम्बुनेत्री. Didn't come out continuously. Okay, doesn't matter. पुनातिलोकानुभयत्र शेषान् पुनातिलोकानुभयत्र शेषान् कस्तान्न सेवेतमर्ष्यमाणः कस्तान्न सेवेतमर्ष्यमाणः. We are doing 7th verse, Amritaji. इति व्यवच्छिद्य स पाण्डवेयः इति व्यवच्छिद्य स पाण्डवेयः प्रायोपवेशं प्रति विष्णुपद्याम् प्रायोपवेशं प्रति विष्णुपद्याम् तद्यौ मुकुन्दाङ्घ्रिमनन्यभावः तद्यौ मुकुन्दा. Is it ghra or gna? Mukundangri. Mukundangri means lotus feet. Okay, because this, I'll just make a note. Dadyau mukundagni mananya bhava. Agni no, gri. Angri is a feet. Oh, re is it? Okay. Angri. Angri is a pada. Mukunda is a lotus. Mukundangri. Okay. Dadyau mukundagri mananya bhava. Mukundangri. Angri. Ra, no? No, and also ng. Also one anuswara ng. Mukundangri. Yeah, mukundangri. Yeah. Anuswara is there. Yeah. Dadyau mukundangri mananya bhava.
मुनिव्रतो मुक्तसमस्तसङ्गः मुनिव्रतो मुक्तसमस्तसङ्गः द्वित्वा मुनिव्रतो इस् अ द्वित्वा तत्रोपजग्मुर्भुवनं पुनानाः तत्रोपजग्मुर्भुवनं पुनानाम्. No, punana. Is it na or nam? No, I said visarga पुनानाः तत्रोपजग्मुर्भुवनं पुनानाः महानुभावा मुनयः सशिष्याः महानुभावा मुनयः सशिष्याः प्रायेण तीर्थाभिगमापदेशैः प्रायेण तीर्थाभिगमापदेशैः वयं हि तीर्थानि पुनन्ति सन्तः स्वयं हि तीर्थानि पुनन्ति सन्तः You can do these four. अथो yeah. अथो विहाये मम मुञ्चलोकं विमर्शितौ हेयतया पुरस्तात् कृष्णाङ्घ्निसेवामधिमन्यमानः उपाविशत्प्रायममर्त्य नद्याम् या वै लसच्छी तुलसी विमिश्र कृष्णाङ्घ्रिरेण्वभ्यधिका भुनेत्री पुनाति लोकानुभयत्रशेषान् कस्तान्न सेवेतमरिष्यमाणः इति व्यवच्छिद्य स पाण्डवेयः प्रायोपवेशं प्रति विष्णुपद्यां दध्यौ मुकुन्दाङ्घ्रिमनन्यभावः मुनिव्रतो मुक्तसमस्तसङ्गः तत्रोपजग्मुर्भुवनं पुनानाः महानुभावा मुनयः सशिष्याः प्रायेण तीर्थाभिगमापदेशैः स्वयं हि तीर्थानि पुनन्ति सन्तः. Excellent. Next four. Nikhila ji or Sri Hari ji for the next four. अत्रेर्वसिष्ठश्च वनः शरद्वान् अत्रेर्वसिष्ठश्च वनः शरद्वात् अत्रेर्वसिष्ठश्च वनः शरद्वान् अरिष्टनेमिर्भृगुरङ्गिराश्च अरिष्टनेमिर्भृगुरङ्गिराश्च. You want higher pitch or what? पराशरो गाधिसुतोऽथ रामः पराशरो गाधिसुतोऽथ रामः विसर्ग पराशरो गाधिसुतोऽथ रामः उत्तथ्य इन्द्रप्रमदेध्मवाहौ उत्तथ्य इन्द्रप्रमदेध्मवाहौ मेधातिथिर्देवल आर्ष्टिषेणः मेधातिथिर्देवल आर्षिषेणः आर्ष्टि मेधातिथिर्देवल आर्ष्टिर्षेणः आर्ष्टिर्नो आर्ष्टि Rekha is not after T. Rekha is after A. So Arshti and not Arshtir. Can you chant again? My connection was not there in between. Can you chant again? Correct. भारद्वाजो गौतमः पिप्पलादः
भारद्वाजो गौतमः पिप्पलादः मैत्रेय और्वः कवशः कुम्भयोनिः मैत्रेय और्वः कवशः कुम्भयोनिः द्वैपायनो भगवान् नारदश्च द्वैपायनो भगवान् नारदश्च अन्ये च देवर्षि ब्रह्मर्षिवर्याः अन्ये च देवर्षिर्ब्रह्मर्षिवर्याः राजर्षिवर्यारुणादयश्च राजर्षिवर्या अरुणादयश्च नानार्षेयप्रवरान् समेतानभ्यर् नानार्षेयप्रवरान् समेतानभ्यर्च्य Sametan, नानार्षेयप्रवर we should stop over there. Nanarsheyyapravaran sametan. There we have to stop. नानार्षेयप्रवरान् समेतान् Abhyarcha Raja Shirasa Vavande. अभ्यर्च राजा शिरसा ववन्दे Sukhopavishteshvatateshu bhuyah. सुखोपविष्टेष्वथ तेषु भूयः Krita pranama svachikirshitaya. कृतप्रणामस्वचिकीर्षितं यत् विज्ञापयामास विविक्तचेताः विज्ञापयामास विविक्तचेताः उपस्थितोऽग्रेऽभिगृहीतपाणिः उपस्थितोऽग्रेभिगृहीतपाणिः गृहीतपाणिः ह्रस्व you keep up पाणिः don't do पाणिः उपस्थितोऽग्रे उपस् उपस्थितोऽग्रेभि उपस्थितोऽग्रेभिगृहीतपाणिः hmm अत्रेर्वसिष्ठस् अत्रेर्वसिष्ठश्च वनः शरद्वान् अरिष्टनेमिर्भृगुरङ्गिराश्च पराशरो गाधिसुतोऽथ रामः उतथ्य इन्द्रप्रमदेध्मवाहौ मेधातिथिर्देवल अर्ष्टिषेणः भारद्वाजो गौतमः पिप्पलादः मैत्रेय और्वः कवशः कुम्भयोनिन् योनिं no योनिः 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 मैत्रेय और्वः कवशः कुम्भयोनिः द्वैपायनो भगवान् नरदश्च sorry भगवान् नारद द्वैपायनो भगवान् नारदश्च hmm अन्ये च देवर्षि ब्रह्मर्षिवर्याः राजर्षिवर्या अरुणादयश्च नानार्षेयप्रवरान् समेतान् अभ्यर्च्य राजा शिरसा ववन्दे very good one more thing actually. yes सुखो सुखोपविष्टेष्वथ तेषु भूयः कृतप्रणामस्वचिकीर्षित्य विक्तचेताः चेताः विसर्ग उपस्थितोऽग्रेभिगृहीतपाणिः चेताः विसर्ग इतः विज्ञापयामास विविक्तचेताः Sorry, my connection is so bad, you know. My God. We'll manage, somehow we'll manage. We have to complete the chapter today. So, now the king too felt much troubled at heart at the thought of his reproachful conduct and said to himself, Oh,
Like a vulgar man, I have behaved very ignobly with that innocent Brahmana of hidden spiritual power. As a result of the disrespect shown by me to the Lord Himself in the form of that saint, some calamity hard to overcome will surely befall me not long afterwards. Let it come directly on me by all means for the expiation of my sin, so that I may not have the courage to repeat it. So over there, the Brahmana was saying we have to be forgetful. But over here, the king has also realized the mistake. He had put the snake. You are having the continuation of the story, right? Who was meditating, and that Rishi's son has cursed him that he will be killed by Takshaka within 7. Then the Brahmana, the father says to son, you can't use your power like that. He was the best king. He was upholding all the things. You cannot use your knowledge just because you know just like that and all the power. So the father says it. But in the meanwhile, king is not knowing all this. King is also feeling bad about his conduct, and he's also expecting that something bad is going to come on him. Okay. Then let fire in the shape of the angered Brahmana race consume this very day the kingdom, the army, and the rich treasury of my accursed self, so that I may not harbor a sinful thought with regard to the Brahmanas, the gods, and the cows hereafter. See how he's self punishing. While thus reflecting, he presently heard how death impelled by the curse of the sage's son awaited him under the appellation of Takshaka. He took upon the fire like poison of Takshaka as a blessing, for he thought the same would speedily arouse dispassion in him who was deeply attached to the world. Now, renouncing this as well as the other world, both of which he had already concluded as worth, rejecting and recognizing the adoration of Krishna's feet as superior to everything else, he sat down on the bank of the Ganga, the river of the immortals, with the resolve to fast until death. My connection is bad now. Please bear with me. The Ganga carries in it the water which excels all other waters due to its contact with the dust of Sri Krishna's feet, mixed with lovely tulasi leaves borne on them, and sanctifies all the worlds both above and below, along with their guardian deities, Indra and others. What dying man would not resort to this holy river? Having thus resolved upon fasting till death on the bank of Ganga, which flows from the feet of Lord Vishnu, and shaken of all attachment to the world, King Parikshit, a scion of Pandu, took a vow to lead the life of a hermit and fixed his mind on the feet of Lord Krishna, the bestower of liberation, with undivided devotion. There arrived with their pupils sages of great spiritual power who brought sanctity to the whole world. Under the pretext of visiting holy places, the saints generally consecrate the place of pilgrimage themselves. There came Atri, Vasishtha, Chavana, Sharadvan, Arishtanemi, Bhrugu, and Angira, Parashara, the father of Vedavyasa, Vishwamitra, the son of Gadi, and Rama, more popularly known as Parashurama, Utathya, Indrapramada, Itmavaha, Medhatiti, Devala, Arishtasena, Bharadwaj, Gautama, Pippalada, Maitreya, Aurava, Kavasha, the jar-born sage Agastya, the island-born Vedavyasa, and the divine sage Narada, as well as other distinguished celestial and Brahmana sages and eminent royal sages, besides other sages such as Aruna. Seeing the foremost of many rishi families gathered there, the king received them with due honor and bowed his head to them. When they were all comfortably seated, he made obeisance to them once more, and standing before them with joined palms, told them with a guileless heart what he intended to do. Okay. I'm still audible only, right? Because my screen has gone small, showing low bandwidth. I'm still audible only, right? Okay.
सूत उवाच महीपतिस्त्वथ तत्कर्म गर्ह्यम् विचिन्तयन्नात्मकृतं सुदुर्मनाः अहो मया नीचमनार्यवत्कृतं निरागसि ब्रह्मणि गूढतेजसि ध्रुवन्ततो मे कृतदेवहेलनात् दुरत्ययं व्यसनं नातिदीर्घात् तदस्तु कामं त्वघनिष्कृताय यथा न कुर्यां पुनरेव मद्धा अद्यैव राज्यं बलमृद्धकोशं प्रकोपित ब्रह्मकुलानलो मे रहत्वभद्रस्य पुनर्न मे भूत् स्वापीयसी धीर्द्विषदेव गोभ्यः सचिन्तयन्नित्थमथा शृणोद्यथा मुने सुतोक्तो निर्वृतितक्षकाख्यः स्वसाधु मेनेन चिरेण तक्षकान् अलं प्रसक्तस्य विरक्तिकारणम् अथो विहाये मम मुञ्चलोकम् विमर्शितौ हेयतया पुरस्तात् कृष्णाङ्घ्रिसेवामधिमन्यमानः उपाविशत्प्रायममर्त्य नद्याम् कावैलसच्छ्रीतुलसी विमिश्र कृष्णाङ्घ्रिरेण्वभ्यधिकाम्बुनेत्री पुनातिलोकानुभयप्रशेषान् कस्तान्न सेवेतमरिष्यमाणः इति व्यवच्छिद्य स पाण्डवेयः प्रायोपवेशं प्रति विष्णुपद्या दध्यौ मुकुन्दाङ्घ्रिमनन्यभावः मुनिव्रतो मुक्तसमस्तसङ्गः तत्रोपजग्मुर्भुवनं पुनाराः महानुभावा मुनयः सशिष्याः प्रायेण तीर्थाभिगमापदेशैः स्वयं हि तीर्थानि पुनन्ति सन्तः अंडर that line स्वयं हि तीर्थानि पुनन्ति सन्तः the tirthas become tirtha because of the saints arrival over there. Atri, now all the list of such glorious saints. Atri Vasishthascha Vanasharadvan Arishtane Dhugurangirascha Parasharo Gadhisutotha Ramaha Uptathya Indra Pramadedhvavahau मेधातिथिर्देवल आर्ष्टिषेणः भारद्वाजो गौतमः पिप्पलादः मैत्रेयोर्वः कवशः कुम्भयोनिः द्वैपायनो भगवान् नारदश्च अन्ये च देवर्षि ब्रह्मर्षिवर्याः राजर्षिवर्या अरुणादयश्च नानार्षेयप्रवरान् समेतान् अभ्यर्च राजा शिरसा ववन्दे सुखोपविष्टेष्वथतेषु भूयः कृतप्रणामस्वचिकीर्षितं यत् विज्ञापयामास विविक्तचेताः उपस्थितोऽग्रेऽधिगृहीतपाणिः. So now probably when we read the Sanskrit, you could relate the meaning with the words. So you should start identifying this. Nikhila ji, you would come. Rajovacha. राजोवाच अहो वयं धन्यतमा नृपाणाम् अहो वयं धन्यतमा नृपाणाम् महत्तमानुग्रहणीयशीलाः महत्तमानुग्रहणीयशीलाः महत्तमानुग्रह महत्तमानुग्रहणीयशीलाः राज्ञाङ्कुलं ब्राह्मणपादशौचात् राज्ञाङ्कुलं ब्राह्मणपादशौचात् दूराद्विसृष्टं बत गर्ह्यकर्म दूराद्विसृष्टं बत गर्ह्यकर्म तस्यैव मेघस्य परावरेशः तस्यैव मेघस्य परावरेशः व्यासक्तचित्तस्य गृहेष्वभीक्ष्णम् व्यासक्तचित्तस्य भीक्ष्णम् गृहेव न गृहेष्व गृहेषु अभीक्ष्णम् व्यातस्य चित्तस्य गृहेष्वभीक्ष्णम् निर्वेदमूलो द्विजशापरूपः निर्वेदमूलो द्विजशापरूपः यत्र प्रसक्तो भयमाशु धत्ते यत्र प्रसक्तो भयमाशु धत्ते
तम्मोपयातं प्रतियन्तु विप्राः तम्मोपयातं प्रतियन्तु विप्राः गङ्गा च देवी धृतचित्तमीशे गङ्गा च देवी धृतचित्तमीशे द्विजोपसृष्टः कुहकस्तक्षको वा द्विजोपसृष्टः कुहकस्ततक्षको वा कुहकस् कुहकस्तक्षको न कुहकस्त द्विजोपसृष्टः कुहकस्तक्षको वा दशत्वलङ्गायत विष्णुगाथाः दशत्वलङ्गायत विष्णुगाथाः पुनश्च भूयाद्भगवत्यनन्ते पुनश्च भूयाद्भगवत्यनन्ते रतिः प्रसङ्गश्च तदाश्रयेषु रतिः प्रसङ्गश्च तदाश्रयेषु महत्सु यामुपयामि सृष्टिम् महत्सु यामुपयास सृष्टिम् उपयामि महत्सु यामुपयामि सृष्टिम् मैत्र्यस्तु सर्वत्र नमो द्विजेभ्यः मैत्र्यस्तु सर्वत्र नमो द्विजेभ्यः सर्वत्र मैत्र्यस्तु सर्वत्र नमो द्विजेभ्यः yes please go राजोवाच राजोवाच अहो वयं धन्यतमा नृपाणां महत्तमानुग्रहणीयशीलाः राज्ञां कुलं ब्राह्मणपादशौचात् दूरात् विसृष्टं बतः गर्ह्यकर्म तस्यैव मेघस्य परावरेशः व्यासक्तचित्तस्य गृहेष्वभीक्ष्णं निर्वेदमूलो द्विजशापरूपः यत्र प्रसक्तो भयमाशु धत्ते तम्मोपयातं प्रतियन्तु विप्राः गङ्गा च देवी धृतचित्तमीशे द्विजोपसृष्टः कुहकस्तक्षको वा दशात्वलङ्गायत विष्णुगाथाः पुनश्च भूयाद्भगवत्यनन्ते रतिः प्रसङ्गश्च तदाश्रयेषु महत्सु यामुपयामि सृष्टिम् मैत्र्यस्तु सर्वत्र नमो द्विजेभ्यः The king said, "We are the most blessed of all monarchs, possessing as we do a character which has deserved the grace of the noblest souls. Alas, the race of kings, the ruling class, is generally far removed from, deprived of the privilege of bearing on their head the water in which the feet of Brahmanas have been washed. Their doings are so reproachful. To me, so sinful and ever so deeply attached to the home, the Lord Himself, who is the ruler of the entire universe, has come in the form of Brahmana's curse that has aroused in me a feeling of aversion to worldly enjoyments. For under such a curse, one who is deeply attached to the world speedily develops dispassion. May the Brahmanas assembled here, as well as Goddess Ganga, know me as a devotee who has approached them for protection. Having fixed his mind on the Lord, urged by Brahmana, let someone who has cunningly assumed the form of Takshaka or Takshaka himself bite me at will. Meanwhile, I implore you to sing the stories of Lord Vishnu. Bowing once more to you, the Brahmanas, I pray, in every birth I take hereafter, may I be blessed with devotion to the immortal Lord Sri Krishna, strong attachment for noble souls, depending on him, and friendship for all. राजोवाच अहो वयं धन्यतमादृपाणात् महत्तमानुग्रहणीयशीलाः राज्ञाङ्कुलं ब्राह्मणपादशौचात् दूराद् विसृष्टं बत गर्ह्यकर्म
तस्यैव मेघस्य परावरेशः व्यासक्तचित्तस्य गृहेष्वभीक्ष्णम् निर्वेदमूलो द्विजशापरूपः यत्र प्रसक्तो भयमाशु धत्ते तम्मोपयातम् प्रतियन्तु विप्राः गङ्गा च देवी धृतचित्तमीशे द्विजोपसृष्टः कुवकस्तृक्षकोभा दशत्वलङ्गायत विष्णुगाथाः पुनश्च भूयाद्भगवत्यनन्ते रतिः प्रसङ्गश्च तदाश्रयेषु महत्सु यामुपयामि सृष्टिम् मैत्र्यस्तु सर्वत्र नमो द्विजेभ्यः। राधा कृष्ण जी। नेक्स्ट 4 इति स्म राजाध्यवसाययुक्तः इति स्म राजाद्यवसाययुक्तः प्राचीनमूलेषु कुशेषु धीरः प्राचीनमूलेषु कुशेषु धीरः उदङ्मुखो दक्षिणकूल आस्ते उदङ्मुखो दक्षिणकूल आस्ते समुद्रपत्न्या स्वसुतन्यस्तभारः समुद्रपत्न्या स्वसुतन्यस्तभारः एवं च तस्मिन्नरदेवदेवे एवं च तस्मिन्नरदेवदेवे प्रायोपविष्टे दिवि देवसङ्घाः प्रायोपविष्टे दिवि देवसङ्घाः प्रशस्य भूमौ व्यकिरन् प्रसूनैः प्रशस्य भूमौ व्यगिरन् प्रशस्य भूमौ व्यगिरन् प्रसूनैः मुदा मुहुर्दुन्दुभयश्च नेदुः उदा मुहुर्दुन्दुभयश्च नेदुः मुदा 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 मुहुर्दुन्दुभयश्च नेदुः महर्षयो वै समुपागताये महर्षयो वै समुपागताये प्रशस्य साध्वित्यनुमोदमानाः प्रशस्य साध्वेत्यनुमोदमानाः ऊचुः प्रजानुग्रहशीलसाराः ऊजुः प्रजानुग्रहशीलसाराः यदुत्तमश्लोकगुणाभिरूपम् यदुत्तमश्लोकगुणाभिरूपम् न वा इदं राजर्षिवर्यचित्रम् न वा इदं राजर्षिवर्यचित्रम् भवत्सु कृष्णं समनुव्रतेषु भवत्सु कृष्णं समनुव्रतेषु समनु समनुव्रतेषु येध्यासनं राजकिरीटजुष्टम् एध्यासनं राजकिरीटजुष्टम् सद्यो जहुर्भगवत्पार्श्वकामाः सद्यो जगुर्भगवत्पार्श्वकामाः You can do these four. इति स्म राजाद्यवसाययुक्तः प्राचीनमूलेषु कुशेषु धीरः उदङ्मुखो उदङ्मुखो दक्षिणकूल आस्ते समुद्रपत्न्या स्वसुतन्यस्तभारः एवं च तस्मिन्नरदेवदेवे प्रायोपविष्टे दिवि देवसङ्घाः प्रशस्य भूमौ व्यकिरन् प्रसूनैः मुदा मुदुर्दुन्दुभयश्च not mudur muhur बुधा बुधा muda muda मुहुर्दुन्दुभयश्च muda yeah. मुदा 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 मुहुर्दुन्दुभयश्च नेदुः महर्षयो वै समुपागताये प्रशस्य साध्वित्यनुमोदमानाः ऊजुः प्रजानुग्रहशीलसाराः यदुत्तमश्लोकगुणाभिरूपम् very good न वा इदं राजर्षिवर्यं चित्रम् not varyam chitram varya chitram
न वा इदं राजर्षिवर्यचित्रं भवत्सु कृष्णं समनुव्रतेषु येध्यासनं राजकिरीडजुष्टं सद्यो भगवत्पार्श्वकामाः. Good. But you will continue for the next four, so we'll go reverse. So your next second turn starts again now only. Sarve vayam tavadihasmahedya. सर्वे वयं तावदिहास्महेद्य कलेवरं यावदसौ विहाय कलेवरय्यावदसौ विहाय लोकं परं विरजस्कं विशोकम् लोकं परं विरजस्कं विशोकम् यास्यत्ययं भागवतः प्रधानः यास्यत्वयं भागवतप्रधानः त्वयं त्ययम् या यास्यत्ययं भागवतप्रधानः महाप्राण आश्रित्य तदृशि गणवचः परीक्षित् आश्रित्य तच्छृगणवचः परीक्षित् समं मधुच्युद्गुरुचाव्यलीकम् समं मधुच्युद्गुरुचाव्यलीकम् आभाषतैनानभिनन्द्य युक्तान् आभाषतैनानभिनन्दयुक्तान् अभिनन्द्य आभाषतैनानभिनन्द्ययुक्तान् शुश्रूषमाणश्चरितानि विष्णोः शुश्रूषमाणश्चरितानि विष्णोः समागताः सर्वत एव सर्वे समागताः सर्वद एव सर्वे वेदा यथा मूर्तिधरास्त्रिपृष्ठे वेदा यथा मूर्तिधरास्त्रिपृष्ठे मूर्तिधरास्ध महाप्राण पृष्ठेस्थ महाप्राणः मूर्तिधरास्त्रिपृष्ठे वेदा यथा मूर्तिधरास्त्रिपृष्ठे पृष्ठे पृष्ठे ओके पृष्ठे हा मेहातवामुत्र च कश्चनार्थम् देयर इज नो अनुस्वार राइट कश्चनार्थ कश्चनार्थः विसर्ग सॉरी नेहाथवामुत्र च कश्चनार्थः नेहाथवामुत्र च कश्चनार्थः ऋते परानुग्रहमात्मशीलम् हृदे परानुग्रहमात्मशीलम् ततश्च वः पृच्छमिमं विपृच्छे ततश्च वः ततश्च वः पृच्छमिमं विवृच्छे विश्रभ्य विप्रा इति कृत्यताया विश्रभ्य विप्रा इति कृत्यतायाम् सर्वात्मना म्रियमाणैश्च कृत्यम् सर्वात्मना म्रियमाणैश्च कृत्यम् शुद्धम् च तत्रामृषताभियुक्ताः शुद्धं च तत्रामृषताभियुक्ताः सर्वे वयं तावदिहास्महेत्य कलेवरं कलेवरं यावदसौ विहाय लोकं परं विरजस्कं विशोकं यास्यत्वयं भागवतप्रधानः आश्रित्य तत् आश्रित्य तदृशिगणवचः परीक्षित् समं मधु आश्रित्य तत् ऋषिगण वचः आश्रित्य तद् ऋषिगणवचः परीक्षित् समं मधुच्युत गुरुचाव्यलीकम् अभाषदैनान अभाषदै not a अभाष अभाष आभाष आ
आभाषदैनानभिनन्त्यं युक्तान् शुश्रूषमाणश्चरितानि विष्णोः समागता सर्वद एव सर्वे वेदा यथा मूर्तिधरास्त्रिपृष्ठे नेहाथवामुत्र च कश्चनार्थः हृदे परानुग्रहमात्मशीलम् Very good. ततश्च वपृच्छमिमं विपृच्छे विश्रभ्य विप्रा इति कृत्यतायां सर्वात्मना म्रियमाणैश्च कृत्यं शुद्धं च तत्रामृषताभियुक्ताः Excellent. Very well done. We'll do another 4 verses, then I'll read the meaning. Rajamma, can you please come? We'll do that and then I'll read together the meaning. Tatra bhavad bhagavan vyasaputraha. तत्रागमद् भगवान् व्यासपुत्रः Tatra bhavad is there. You have gamat? Bhagavan is there No. for me. Tatra bhavad. Before bhagavan? Tatragama. Gama. Okay, we have bhava over here. Tatra bhavad. Okay, you keep gama only, but it is tatra. Yadrichaya gamatamanon यदृच्छया गामटमानोऽनपेक्षः अलक्ष्यलिङ्गो निजलाभतुष्टः अलक्ष्यलिङ्गो निजलाभतुष्टः Where did it go? वृतश्च बालैरवधूतवेषः ऋतश्च बालैरवधूतवेषः So over here, right. बोलिए शुकदेव भगवान जी की जय. So Shukdeva's avatar happens over here. So right over there, we should stop over here and say, बोलिए शुकदेव भगवान जी की जय. बोलिए और शुक शुकदेव भगवान. हाँ, देव no, शुक भगवान also is enough. बोलिए शुक भगवान जी की जय. बोलिए शुक भगवान जी की जय. Then तं द्व्यष्टवर्षं सुकुमारपाद करोरुबाहं सकपोलगात्रम्. तन्व्यष्टव. Can you repeat once again? Yes. तं द्व्यष्टवर्षं सुकुमारपाद करोरुबाहं सकपोलगात्रम्. तन्व्यष्टवर्षं सुकुमारपादकरोरुबाह्वंसकपोलगात्रम्. चार्वायताक्षोन्नसतुल्यकर्ण सुभ्रवाननं कम्बुसुजातकण्ठम्. चार्वायताक्षोन्नसतुल्यकर्ण शुभ्राननं कम्बुसुजातकण्ठम्. निगूढजत्रुं पृथुतुङ्गवक्ष निगूढचत्रुं पृथुतुङ्गवक्ष समावर्तनाभिं वलिवल्गुदरं च. 1 minute. निगूढजत्रुं पृथुतुङ्गवक्षः समावर्तनाभिं वलिवल्गूदरं च. दिगम्बरं वक्त्रविकीर्णकेशम्. दिगम्बरं वक्त्रविकीर्णकेशम्. प्रलम्बबाहुं स्वमरोत्तमाभम्. प्रलम्बबाहुं स्वमरोत्तमाभम्. श्यामं सदा पीचवयोऽङ्गलक्ष्म्या. श्यामं सदा पीच्यवयोऽङ्गलक्ष्म्या. स्त्रीणां मनोज्ञं रुचिरस्मितेन. स्त्रीणां मनोज्ञं रुचिरस्मितेन. प्रत्युत्थितास्ते मुनयः स्वासनेभ्यः. प्रत्युत्थितास्ते मुनयः स्वासनेभ्यः. तल्लक्षणज्ञा अपि गूढवर्चसम्. तल्लक्षणाज्ञा अपि गूढवर्चसम्. Shall I repeat the 4? Yes, correct. तत्रागमद् भगवान् व्यासपुत्रः
यदृच्छया गामटमानो नपेक्षः अलक्षलिङ्गो निजलाभतुष्टः वृतश्च बालैर्वधूतवेषः बोलिये अवधूतवेश. बालैरवधूतवेषः. Correct. बोलिए शुक महाराज की जय. Okay, Right? fantastic. Yes, yes. त्वन्व्यष्टवर्षं सुकुमारपादकरोरुहभां पुंसकपोलगात्रम् चार्वायताक्षोन्नसतुल्यकर्ण शुभ्रान् चार्वायताक्षोन्नसतुल्यकर्ण शुभ्रान्वनं Subhra, कम्बुसुजात. no. Instead of saying Subhra, say Subhra. Va should come. Subhra. सुभ्वाननं कम्बु Correct. सुभ्वाननं कम्बुसुजातकण्ठं Yes, very pretty there. निगूढचत्रुं मृदुतुङ्गवक्षसमावर्तनाभिं वलिवल्गूदरं च दिगम्बरं वक्त्रविकीर्णकेशं प्रलम्बबाहुं स्वमरोत्तमाभं श्यामं सदा पीच्यवयोऽङ्गलक्ष्म्या स्त्रीणां मनोज्ञं रुचिरस्मितेन प्रत्युत्थितास्ते मुनयः स्वासनेभ्यः तल्लक्षणाज्ञा अपि गूढवक्षसम्. Excellent. Thank you, Rajana. What has happened is the time is up and we have 15 minutes gap. So first we'll complete the chanting to get the completion and then we'll go for the reading. After meaning, if there is time, then I will chant. Otherwise, next week I can chant or I can send the audio. Okay. So, Mataji. Savishnuratotithaya आगताय स विष्णुरातोतिथयः आगताय don't do तिथय आगताय. So अतिथयः आगताय, there is a visarga, but then it is tithaya आगताय. correct. तस्मै सपर्यां शिरसा जहार. तस्मै सपर्यां शिरसा जहार. ततो निवृत्ता ह्यबुधा स्त्रियोर्भकाः. ततो निवृत्ता ह्यबुधा स्त्रियोर्भकाः. महासने सोपविवेश पूजितः. I went again. ससंवृतस्तत्र महान् महीयसा. संवृतस्तत्र महान् महीयसा. ब्रह्मर्षि देवर्षि संघैः. ब्रह्मर्षि राजर्षि देवर्षि संघैः. व्यरोचतालं भगवान् यथेन्दुः. व्यरोचतालं भगवान् यथेन्दुः. ग्रहर्क्षतारानिकरैः परीतः. ग्रहर्क्षतारानिकरैः परीतः. प्रशान्तमासीनमकुण्ठमेधसम्. मुनीन्द्रपो भागवतोऽभ्युपेत्य प्रणम्य मूर्ध्ना वहितः कृताञ्जलिः. नत्वा गिरासूनृतयान्वपृच्छत्. You can do this. Okay. स विष्णुरातोतिथ
स विष्णुरातोतिथय आगताय स विष्णुरातोतिथय आगताय तस्मै सपर्यां शिरसा जहार ततो निवृत्ता ह्युब्बुधा स्त्रियोर्भकाः महासने सोपविवेश पूजितः ससंवृतस्तत्र महान् महीयसां ब्रह्मर्षिराजर्षि देवर्षि संघैः व्यरोचतालं भगवान् यथेन्दुः ग्रहक्षतारानिकरैः परीतः प्रशान्तमासीनमकुण्ठमेधसं मुनिनृपो भागवतोऽभ्युपेत्य प्रणम्य मूर्ध्ना वहितः कृताञ्जलिः नत्वा गिरासूनृतयान्वपृच्छत्. Thank you, Lataji. Very nicely chanted. Mukhilaji, Om Shri Hariche. First one we'll do 5 verses, second one we'll do the 4 verses and the last line. Parikshiduvacha परीक्षिदुवाच Aho adya vayam brahman अहो अद्य वयं ब्रह्मन् सत्सेव्याः क्षत्रबन्धवः सत्सेव्याः क्षत्रबन्धवः कृपयातिथिरूपेण भवद्भिः कृपयातिथिरूपेण भवद्भिः तीर्थकाः कृताः तीर्थकाः कृताः because bha is going to be in this and vadbhi tirthaka krita is going to be in other. So I think we should keep it together. Krupaya tithi rupena bhavadbhi tirthaka kritaha. Like that only we'll have to do. So the chandas is not matching. कृपयातिथिरूपेण कृपयातिथिरूपेण भवद्भिस्तरि No. It should be sorry. It was my mistake. Krupaya tithi rupena. Like that. Sorry. कृपयातिथिरूपेण भवद्भिस्तीर्थकाः कृताः भवद्भिस्तीर्थकाः कृताः येषां संस्मरणात् पुंसाम् येषां संस्मरणात् पुंसां सद्यः शुध्यन्ति वै गृहाः सद्यः शुध्यन्ति वै गृहाः किं पुनर्दर्शनस्पर्शपाद शौचासनादिभिः किं पुनर्दर्शनस्पर्शपादश्चौ किं पुनर्दर्शनस्पर्शपादशौचासनादिभिः किं पुनर्दर्शनस्पर्शपाद शौचासनादिभिः किं पुनर्दर्शनस्पर्शपादशौचासनादिभिः Very good. सान्निध्यात् सान्निध्यात्ते महायोगिन् सान्निध्यात्ते महायोगिन् पातकानि महान्त्यपि पातकानि महान्त्यपि सद्यो नश्यन्ति वै पुंसाम् सद्यो नश्यन्ति वै पुंसाम् विष्णोरिव सुरेतराः विष्णोरिव सुरेतराः अपि मे भगवान् प्रीतः अपि मे भगवान् प्रीतः कृष्णः पाण्डुसुतः प्रियः कृष्णः पाण्डुसुतप्रियः पैतृष्वसेयप्रीत्यर्थम् पैतृष्वसेयप्रीत्यर्थम् तद्गोत्रस्यात्तबान्धवः तद्गोत्रस्यात्तभा तद् तद्गोत्रस् तद्गोत्रस्यात्तबान्धवः करेक्ट अन्यथा ते व्यक्तगतेः अन्यथा ते व्यत् अन्यथा ते व्यक्तगतेः दर्शनन्दः कथं नृणाम् दर्शनन्नः
कथं नृणाम् नितरां म्रियमाणानाम् नितरां म्रियमाणानाम् संसिद्धस्य वनीयसः। संसिद्धस्य वनीयसः। हम्म। परीक्षितुवाच अहो अद्य वयं ब्रह्मन् सत्सेव्याः सत्सेव्याः क्षत्रबन्धवः सत्सेव्याः फुल् विसर्ग। सत्सेव्याः क्षत्रबन्धवः कृपयाति कृपयातिथिरूपेण भवद्भ्युस्तीर्थकाः कृताः येषां संस्मरणात् पुंसां सद्य सद्यः शुध्यन्ति वै गृहाः किं किं पुनर्दर्शनस्पर्शपाद किं किं पुनर्दर्शनस्पर्श पादशौच। किं पुनर्दर्शनस्पर्शपादशौचासनादिभिः सन्निध्यात्ते महायोगिन् मिथ्यप्ते सन् सा सन्निध्यात्ते sound right sa ano sound akima, no san only, you are saying sun, I'm saying akima, san san nidhyate. सान्निध्यात्ते महायोगिन् पातकानि महान्त्यपि सद्यो नश्यन्ति वै पुंसां विष्णोरिव सुरेतराः अपि मे भगवान् प्रीतः कृष्णः पाण्डुसुतप्रियः पैतृष्वसेयप्रीत्यर्थम् तद्गोत्रस्यात्तबान्धवः अन्यथा ते व्यक्तगते गति अन्यथा ते व्यक्तगतेः अन्यथा ते व्यक्तगतेः दर्शनन्नः कथं नृणाम् नितरां म्रियमाणानां संसिध्यस्य वनीयसः मध्यस्य धस्य। संसिद्धस्य वनीयसः निखिलाजी कंटिन्यू। अतः पृच्छामि संसिद्धिम् अतः पृच्छामि संसिद्धिम् योगिनां परमं गुरुम् योगिनां परमं गुरुम् पुरुषस्येह यत् कार्यम् पुरुषस्येह यत्कार्यम् म्रियमाणस्य सर्वथा म्रियमाणस्य सर्वथा यच्छ्रोतव्यमथो जप्यम् यच्छ्रोतव्यमथो जप्यम् यत्कर्तव्यं नृभिः प्रभो यत्कर्तव्यं नृभिः प्रभो स्मर्तव्यं भजनीयं वा कर्तव्यं भजनीयं वा ब्रूहि यद्वा विपर्ययम् ब्रूहि यद्वा विपर्ययम् नूनं भगवतो ब्रह्मन् नूनं भगवतो ब्रह्मन् गृहेषु गृहमेधिनाम् गृहेषु गृहमेधिनाम् न लक्ष्यते ह्यवस्थानम् न लक्ष्यते ह्यवस्थानम् अपि गोदोहनं क्वचित् अपि गोदोहनं क्वचित् सूत उवाच सूत उवाच एवमाभाषितः पृष्टः एवमाभाषितः पृष्टः स राज्ञाश्लक्ष्णया गिरा स राज्ञा श्लक्ष्णया गिरा प्रत्यभाषत धर्मज्ञः प्रत्यभाषत धर्मज्ञः भगवान् बादरायणिः। भगवान् बादरायणिः Somebody put in Daily Gita 5 minutes extra needed. We'll finish in 5 minutes. Om Tat Sat ॐ तत्सत् इति श्रीमद्भागवते महापुराणे इति श्रीमद्भागवते महापुराणे वैयासिक्याम् वैयासिक्याम् अष्टादशसाहस्र्याम्
अष्टादशसाहस्र्याम् पारमहंस्यां संहितायां पारमहंस्यां संहितायां प्रथमस्कन्धे प्रथमस्कन्धे शुकागमनं नामैकोनविंशोऽध्यायः। शुकान् शुकाग् शुकागमनन्नै नामैकोनविंशोऽध्यायः। हरि ओम् तत्सत् हरि ओम् तत्सत् इति प्रथमस्कन्धः समाप्तः। इति प्रथमस्कन्धः समाप्तः। श्रीकृष्णार्पणमस्तु। श्रीकृष्णार्पणमस्तु। अतः पृच्छामि संसिद्धिं योगिनां परमं गुरुं पुरुषस्येह यत्कार्यं म्रियमाणस्य सर्वथा यच्छ्रोतव्यमथो जप्यं यत्कर्तव्यं नृभिः प्रभो स्मर्तव्यं भजनीयो वा ब्रूहि यद्वा विपर्ययम् नूनं भगवतो ब्रह्मन् गृहेषु नूनं भगवतो ब्रह्मन् गृहेषु गृहमेधिनां न लक्ष्यते ह्यवस्थानम् अपि गोदोहनं क्वचित् सूत उवाच एवमाभाषितः पृष्टः स राज्ञा श्लक्ष्णया गिरा प्रत्यभाषत धर्मज्ञः भगवान् बादरायणिः। ॐ तत्सत् इति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसाहस्र्याम् पारमहंस्यां संहितायां प्रथमस्कन्धे शुकागमनन्नामैकोविंशोऽध्यायः। Sorry. शुकागमनं नामैकोन is there. Ekona una. शुकागमनन्नामैकोनविंशोऽध्यायः। इति प्रथमस्कन्धः समाप्तः। हरिः ओम् तत्सत्। श्रीकृष्णार्पणमस्तु। Excellent. Thank you, Nikhilaji. So, with His grace, somehow on today's Sankalpit time we have completed, but in the mind there is not yet completion until we know what we have read. We'll do that in the next class. But one request to all of you, you all read the meaning tonight itself. Soon after the class, finish the reading of the meaning so that in the head there is a completion. I will also read it for myself. In our head, on our own journey, it is a completion. Next week, we will read the meaning in the class for the class formality, and I'll do the chanting, and we'll go into the second skanda. And I'll put in the group, I'll give 2 weeks. Please volunteer whoever wants to summarize the chapters. Seeing the number of volunteers, I will divide the chapter. How many? If we have got 6 people, then we can do like three chapters. Summary of the first skandha, so that we have the summary. So if anybody wants to do a presentation and come of their chapter, anybody wants to say some story and say something, whatever, but that allocated chapter, then you should be able to summarize. So this, I'll give 2 weeks. I'll post it now. So we have 2 weeks preparation time. Next we'll start the second chapter, second canto, we will start immediately. The summary of the first canto will come in 2 weeks' time. And if you think you need more time, we can have it in 3 weeks also. But when it is fresh in mind, it is easier. The first chapter we have finished quite a long time ago. But still, we will do the summary so that everything cannot be read by everybody. So when people will give us summary, it will fill us and we will have our one canto ready. And you can see whatever you want. If you want to do a presentation and come, if you want to make notes and put it in the group and then say, I'll leave the choice to you. So His utmost krupanas that finally we have reached this stage. And it's a beautiful stage that be able to read Bhagavatam, the first canto. Then the second will be more simpler.
Fifth one is the toughest one of all, but it will be easier by the time we reach over there, since we'll get the feel of what are the verses, tone and the texture. Like in Gita, we have certain tone. In Bhagavata's tone, we will get adjusted. Let's complete it with the Purna Mantra and go for the daily Gita, who are already 5 minutes delay, which is like, 10:21 in Singapore. Oh. पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ओम् श्रीगुरुभ्यो नमः हरिः ओम् श्रीकृष्णार्पणमस्तु Hari Om, everyone. Thank you for joining. See you all next week. Don't sleep without reading the Thank you, meeting. Varsha ji. Yes. Hari Thank you, Om. Varsha. धन्यवादः शुभरात्रि धन्यवाद. Shubharatri.